प्रतिपादकं यत् प्रवदन्ति बुद्धेः अधिष्ठितं सत्पुरुषेण सांख्याः व्यक्तस्य कृत्स्नस्य तदेकबीजम् अव्यक्तमीशं गणितं च वन्दे। अद्य वयं भास्करीय बीजगणिते शून्य परिकल्पनस्य शून्य विषयकस्य परिचर्चां कुर्मः। यथा जानीमो वयं यत् अस्माकं भास्करीय गणिते अथवा भारतीय गणित परंपरायां शून्यस्य परिकल्पना, शून्यस्य विन्यासः, शून्य गणितस्य काचित् विशिष्टा चर्चा प्राप्यते। तत्र आचार्य भास्करेण व्यक्तगणितेपि लीलावत्यां शून्य प्रकरणं प्रतिपादितं। तथैव अस्मिन् बीजगणितेपि आचार्य भास्करेण शून्य परिकल्पनम् अर्थात शून्येन साकं किमपि योजयामः, शून्यतः किमपि वियोजयामः अथवा शून्येन साकं गुणनेन भजनेन का स्थितिः जायते इति विषयिणी चर्चा आचार्येण विहिता। तत्रोच्यते आचार्येण खयोगे वियोगे धनर्णं तथैव च्युतं शून्यतस्तद्विपर्यासमेति इति सूत्रमस्ति। खयोगे वियोगे धनर्णं तथैव च्युतं शून्यतस्तद् विपर्यासमेति। च्युतं शून्यतस्तद् विपर्यासमेति। इदं सूत्रमस्ति ख संकलन व्यवकलनस्य। आशयः कः? खयोगे वियोगे शून्ये किमपि योज्यते, शून्यतः किमपि वियोज्यते वा, धनञ्च ऋणं च यथा अस्ति तथैव तिष्ठति। खयोगे वियोगे धनर्णं तथैव। यथा शून्य संख्यायां शून्ये किमपि योज्यते तर्हि सा संख्या यादृशी आसीत् योजनात् प्राक् सा संख्या तद्वदेव अग्रिमेपि भवति, पञ्च एव भविष्यति। अत्र न तु संख्यायां परिवर्तनं न च तस्याः संख्यायाः धनत्वे ऋणत्वे वा किमपि परिवर्तनं भवति। अतः उच्यते खयोगे वियोगे धनर्णं तथैव। पुनः अग्रिमे चरणे किम् उच्यते? च्युतं शून्यतस्तद् विपर्यासमेति। च्युतं शून्यतस्तद्, यदि शून्यतः ख इत्युक्ते खम् इत्यस्य नाम अस्माकं शून्यमस्ति। अतः शून्यतः इत्युक्ते यदि काचिदपि संख्या शून्यतः न्यूनीक्रियते तर्हि यदि धनात्मिका संख्या विद्यते सा संख्या ऋणात्मिका भवति। ऋणात्मिका संख्या यदि विमोच्यते तदानीं सा ऋणात्मिका संख्या धनात्मिकायां परिवर्तयति। इत्येव उच्यते च्युतं शून्यतस्तद् विपर्यासमेति। यदि शून्यतः सा संख्या अपसार्यते, न्यूनीक्रियते, तदानीं यदि संख्या धनात्मिका अस्ति चेत् फलरूपेण तस्याः संख्यायाः ऋणात्मकत्वं भवति। यदि च सा संख्या ऋणात्मिका अस्ति तदानीं तस्याः संख्यायाः धनात्मकं भवति। इत्येव आशयः द्वितीयचरणस्य। उदाहरणं च यत् अनयैव यदि शून्यतः शून्यं वा एका संख्या अपरा च पञ्च वर्तते, सा धनात्मिका भवतु वा निरात्मिका भवतु। धनात्मिका अस्ति चेत् ऋणत्वे कृते सति ऋणपञ्चम मानानि भवन्ति। धनात्मकत्वे सति यदि इयं संख्या धनात्मिका अस्ति चेत् ऋणात्मिकायां संख्यायाः अस्याः परिवर्तनं जातम्। यदि च इयं संख्या ऋणात्मिका अर्थात् शून्यतः ऋणात्मकस्य पञ्चमानस्य विशोधनं क्रियते चेत् सा संख्या पञ्च भवति। अतः किमस्ति? सामान्यतो अस्माभिः शून्यतः यदि काचित् संख्या विशोधनीया तदानीं
सा संख्या स्वीयां धनात्मिकां प्रकृतिं परित्यज्य ऋणात्मिका भवति, ऋणात्मिकां च प्रकृतिं परित्यज्य धनात्मिका भवति। अतएव आचार्येण उक्तं च्युतं शून्यतस्तद् विपर्यासमेति। अत्र कश्चन दार्शनिकोऽपि पक्षः अस्ति, शून्यम् इत्युक्ते अस्माकं ब्रह्म अस्ति, खयो ख इति अस्माकं दर्शनशास्त्रे ख पदेन ब्रह्म इति पदं तत्र पर्यायवाचनं पदमस्ति। अतः ब्रह्मतः च्युतः ब्रह्म पदात् अर्थात शून्यात् अथवा ईश्वरात् अथवा अस्माकं यत् आत्मतत्त्वम् अस्ति ततः च्युतश्चेत् कश्चन स विपर्यासमेति इति आचार्य भास्करस्य कथनस्य आशयः। वस्तुतः भास्करस्य इदं वैशिष्ट्यमस्ति यत् गणितेन साकम् आचार्य भास्करः शनैः शनैः भारतीय दार्शनिक पक्षाणामपि प्रतिपादनं करोति। अतः आचार्य भास्करस्य अयम् अभिप्रायः यत् शून्यतः कश्चन च्युतः काचित् संख्या च्युता चेत् सा संख्या स्वीयां प्रकृतिमेव परिवर्तयति। यथा गणिते शून्ये किमपि योज्यते तस्यां संख्यायां किमपि परिवर्तनं नास्ति। यदि शून्ये ऋणात्मकं 5 अपि योज्यते तदानीमपि अस्मिन् माने किमपि परिवर्तनं नायाति। विशोध्यते चेत् केवलं स्वरूपे परिवर्तनं भवति। धनात्मकं चेत् ऋणात्मकं, ऋणात्मकं चेत् धनात्मकं, संख्यायां किमपि अन्तरं न समायाति इत्येव तावत् आशयः आचार्य भास्करस्य वर्तते। तत्र विपर्यासमेति इदम् उदाहरणम् अग्रे दत्तमस्ति आचार्येण। आचार्य भास्करीय बीजगणितस्य उदाहरणमस्ति रूपत्रयं स्वं क्षयगं च खं च किं स्यात् खयुक्तं वद खाच्युतं च। उदाहरणमस्ति रूपत्रयं स्वं क्षयगं च खं च किं स्यात् खयुक्तं, किं स्यात् खयुक्तं वद खाच्युतं च। रूपत्रयम् इत्युक्ते रूपत्रयं विद्यते, स्वं धनात्मकं रूपमस्ति, क्षयगं च खं च, पुनश्च एकस्याम् अवस्थायाम् इदमेव रूपत्रयं क्षयात्मकमपि अस्ति। अतः रूपत्रयं स्वं क्षयगं च खं च किं कर्तव्यं? खं च विद्यते, अपरत्र खं च विद्यते, पुनश्च खं विद्यते। किं स्यात् खयुक्तं वद खाच्युतं च। एकत्र खेन साकं योगः कर्तव्यः, अपरत्र खेन साकं वियोगः कर्तव्यः इत्युच्यते। एकत्र धनात्मकस्य त्रयस्य योगः क्रियते चेत् अस्माकं पार्श्वे यथा इयं संख्या विद्यते सैव संख्या लभ्यते। पुनः विपर्यासः क्रियते चेत् इयं संशोध्यमानं यत् त्रयमस्ति तद् ऋणात्मके अस्ति, तस्याः संख्यायाः ऋणात्मकमानस्य धनत्वं मत् भविष्यति। अतः यदि ऋणं कुर्मश्चेत् स्वरूपे परिवर्तनं, धनं कुर्मश्चेत् यथावत् सा संख्या स्थापनीया इत्येव उदाहरणे आचार्येण स्पष्टीकृतं। रूपत्रयं स्वं क्षयगं च खं च किं स्यात् खयुक्तं वद खाच्युतं च। अग्रिमे किमुच्यते? अग्रिमे अस्ति योगान्तरानन्तरं गणनविधिः अस्ति। गुणन भाजन संख्यायां शून्यस्य किं वैशिष्ट्यं? यतोहि शून्यस्य तु वर्गादिकं न भवति, अतः शून्येन साकं काचित् संख्या गुण्यते अथवा शून्यः कयाचित् संख्यया सह गुण्यते, तदानीं किं भवति इति सामान्यतया वयं जानीमः। परन्तु अयं च सिद्धान्तः आचार्य भास्करेण सूत्रे प्रतिपादितः। वधादौ वियत्खस्य खं खेन घाते, खं खेन घाते, वधादौ वियत्खस्य खं खेन घाते खहारो भवेत् खेन भक्तश्च राशिः। खहारो भवेत् खेन भक्तश्च राशिः।
इदं सूत्रमस्ति वधादौ वियतखस्य खमखेन घाते खहारो भवेत् खेन भक्तश्च राशिः। आशयः कः? वियत वधादौ खस्य वियत अर्थात कयापि संख्यया सह शून्यस्य गुणनं क्रियते सा संख्या शून्यमेव भवति। खम घाते खेन वा घाते, यदि कयाचित् संख्यया सह खम गुण्यते उत वा खेन साकं काचित् संख्या गुण्यते, उभयत्रापि फलं वियत एव भवति। आशयः कः? यदि गुणनम, गुणनम इत्युक्ते संपर्कः, गुणनम इत्युक्ते योजनम, गुणनम इत्युक्ते तल्लीनता, यदि ब्रह्मणा साकं तल्लीनता भवति तदा साक्षात् यथा जीवः ब्रह्मवद् भवति तस्मिन्नेव परिवर्तते, तथैव यदि काचित् संख्या शून्येन साकं गुण्यते तदानीं सा संख्यापि शून्ये अर्थात ब्रह्मणि परावर्तिता भवति इत्येव आचार्य भास्करस्य आशयः। वधादौ, वधादौ इत्युक्ते वध अपि क्रियते चेत् भाजनमपि अग्रे इक्षते आचार्याणाम्, अतः वधादौ वियतखस्य खमखेन घाते। खेन गुण्यते काचिदपि संख्या अर्थात रूपत्रयस्य गुणनं क्रियते चेत् तदानीमपि शून्यमेव, शून्येन साकं कापि संख्या गुण्यते चेत् तदानीमपि शून्यमेव आयाति। अग्रे किमुच्यते? खहारो भवेत् खेन भक्तश्च राशिः। खहारः भवेत् खेन भक्तश्च राशिः। वधादौ इत्यत्र वधादौ इति पदेन गुणनमपि ग्राह्यं भजनमपि ग्राह्यं। यदि खम शून्येन साकं कस्याश्चन संख्यायाः गुणना क्रियते चेत् अस्माभिः शून्यं लभ्यते। यदि खम खेन घाते, यदि शून्यं किमपि तावत् तथा भूता राशिः वर्तते यस्य मानं शून्यसदृशं, सा संख्यापि कयाचित् अन्यया संख्यया यदि शून्यं भाज्यते तदानीं सा संख्यापि शून्यवत् एव परिवर्तते। परन्तु यदि काचिदपि संख्या शून्येन भाजिता भवति तदानीं सा संख्या खहरपदवाच्या भवति। अतएव उच्यते खहारो भवेत् खेन भक्तश्च राशिः। अर्थात या कापि राशिः गणिते भागप्रक्रियायाम् एकः भवति अंशः अपरश्च भवति हरः। हरांशयोः यदि ख हरे अस्ति अर्थात कस्याः अपि संख्यायाः हरात्मके माने शून्यं विद्यते अर्थात काचिदपि संख्या शून्येन भाजिता भवति सा संख्या किमुच्यते? खहारः। तस्य परिष्कारशब्दः खहरः इति। खहर कल्पना भास्करस्य काचिद् विशिष्टा कल्पना वर्तते। ख इति शून्यं, हर इति हरे। यदि काचिदपि संख्या शून्येन भाजिता भवति तदानीं सा संख्या खहर पदवाच्या भवति। खहर इत्यनेन आधुनिकगणिते अस्य इनफाइनाइट इति उच्यते। अस्य स्वरूपम् इदमस्ति। अर्थात कस्यामपि अवस्थायाम् अयं हरः अंशं प्रति न प्राप्नोति। हराणां बहुधा योगः अपि क्रियते चेत् कथमपि हरः अंशतुल्यो भवितुं नार्हति इति कृत्वा सा राशिः भागफलरूपेण अनन्तं प्रति गच्छति। कीदृक् अनन्तः इति अग्रे आचार्येण सोदाहरणेन निवेद्यते। परन्तु सामान्यतया अयं नियमः यदि अंशे शून्यः वर्तते तदानीं फलं शून्यं भवति। यदि शून्यं हरे विद्यते तदानीं फलम् अनन्तम् आयाति। अतः अयम् अनन्तराशिरेव अस्माभिः खहरपदेन उच्यते। अतः आचार्याणाम् इदं सूत्रं भवति वधादौ वियत्खस्य खमखेन घाते खहारो भवेत् खेन भक्तश्च राशिः। कीदृक् अयं प्रकल्पः? खहर राशिश्च महत्वपूर्णः वर्तते। तत्र खहर राशेः किं स्वरूपं किं च वैशिष्ट्यम् इति आचार्येण अग्रिमे पद्ये एकेन दार्शनिकेन पद्येन उक्तं। तत्र खहरस्य किं वैशिष्ट्यं? यदि दशसंख्यापि अस्माभिः शून्येन भज्यते चेत् सापि संख्या अनन्तं प्रति गच्छति।
यदि शतसंख्या भाज्यते चेत सापि संख्या अनंतं प्रति गच्छति। अतः या कापि संख्या शून्येन भाजिता भवति सा संख्या अनंतं प्रति गच्छति इति आचार्याणाम् आशयः। भाग प्रक्रियायां तु सामान्यः नियमः अस्ति। उदाहरणम् आचार्येण दत्तम्। आदौ भागोदाहरणं कुर्मः। भागोदाहरणम् आचार्येण दत्तमस्ति। तत्र उदाहरणमस्ति द्विघ्नं त्रिहृत्कं खहृतं च कं च किं स्यात् खयुक्तं वदखाच्युतं च। द्विघ्नं त्रिहृत्कं खहृतं त्रयं च शून्यस्य वर्गं वद मे पदं च। शून्यस्य वर्गादिकं क्रियते तदानीमपि शून्यमेव आयाति। वधादौ वियत्खस्य खम्खेन घाते शून्यस्य शून्येन साकं गुणनं कुर्मः तदानीमपि शून्यमेव आयाति। वर्गमूलं नयामः तदानीमपि शून्यमेव आयाति। अतः वधादौ वियत्खस्य वधादिकर्मणि शून्येन साकं यदि काचित् प्रक्रिया अनुस्रियते तदानीं फलं शून्यमेव आयाति। उदाहरणं किं दत्तं? द्विघ्नं त्रिहृत्खं खहृतं त्रयं च। द्विघ्नं त्रिहृत्खं द्विघ्नं त्रिहृत्खं उभाभ्यां यदि अत्र शून्येन साकं गुणनं क्रियते उभयत्र फलं शून्यमेव लभ्यते। शून्यमेव लभ्यते। द्विघ्नं त्रिहृत्खं खहृतं त्रयं च किं स्यात् खयुक्तं वदखाच्युतं च। किं स्यात् खयुक्तं वदखा शून्यस्य वर्गं वद मे पदं च। शून्यस्य वर्गं शून्यस्य वर्गादिकं क्रियते तदपि शून्यं। शून्यस्य वर्गमूलादिकं क्रियते तदपि शून्यम्। अतः वधादौ वियत्खस्य खम्खेन भाते खहारो भवेत् खेन भक्तश्च राशिः। पुनः यदि काचिदपि संख्या शून्येन भाजिता भवति कथंचित् इयमेव गुणिता स्यात् शून्यत्वं लभते। यदि शून्यं द्विभिर्भाज्यते संख्याद्वयेन भाज्यते चेत् फलं शून्यमेव आयाति। परन्तु यदि शून्येन संख्याद्वयं भाज्यते चेत् इयं शून्यसंख्या कदापि अपि कियतापि कालेन संख्याद्वयं न प्राप्नोति। अतः अत्र इयं राशिः खहरपदवाच्या भवति। पुनश्च अस्यैव अपरं नाम अनन्तः। अनन्तः गणिते अनन्तराशिः इति अस्माभिः उच्यते। अनन्तश्रेणी अपि अस्ति, अनन्तश्रेणी अपि अस्ति, अनन्तसंख्या अपि अस्ति। यत्र कुत्रापि काचित् संख्या शून्येन भाजिता भवति तदानीम् अनन्तमेव फलं प्राप्यते। अस्य उपलाक्षणिकम् एकं पद्यम् आचार्येण निरूपितम्। अनन्ते किमपि वयं दद्मः तद् अनन्तमेव भवति। अनन्तात् यावत् किमपि वयं बहिः निस्सारयामः अवशिष्टम् अनन्तमेव भवति। अतः शून्यस्य इदं वैशिष्ट्यं यत् शून्येन भाजिते सति अनन्तत्वं लभ्यते तस्मिन् अनन्ते किमपि परिवर्तनं जायते। अतः खहर समूहः खहरः अविकारकः वर्तते। तत्र अविकारी पदमस्ति। खहरे किमपि अन्तरं न जायते, अविकारी पदमस्ति। किमुक्तम् आचार्येण श्लोकमध्ये तत्र अस्ति निरूपितम् अस्मिन् विकारः खहरेण राशा। अस्मिन् विकारः खहरेण राशा राशा वपि प्रविष्टेष्वपि निःसृतेषु वपि प्रविष्टेष्वपि निःसृतेषु बहुष्वपि स्याल् लय सृष्टि काले। बहुष्वपि स्याल् लय सृष्टि काले नन्ते च्युते भूत गणेषु यदवत्। भूत गणेषु यदवत्। अस्मिन् विकारः खहरेण राशा।
अस्मिन् खहर राशौ किमपि अंतरम नायाति, कश्चन अपि विकारः नोत्पद्यते। कदा नोत्पद्यते? अपि प्रविष्टेषु अपि निःसृतेषु अपि। यदि अस्याः संख्यायाः किमपि निस्सार्यते उत वा किमपि योज्यते तदानीं स खहर राशिः खहर एव तिष्ठति। अनंत राशिः अनंत, यथा जानीमो वयम् अनंत संख्यायां यदि अनंतमपि पुनः योज्यते तदानीम् अपि फलम् अनंतमेव भवति। अतः अनंत राशौ खहर राशौ किमपि अस्माभिः योज्यते उत वा किमपि निस्सार्यते चेत् अविकृत एव तस्य स्थितिः भवति। तत्र उपलक्षणं दत्तं। कथं भवति? यथा अपि प्रविष्टेष्वपि निःसृतेषु। उदाहरणम् अस्ति किं? बहुष्वपि स्यात् लयसृष्टिकाले। यथा लयकाले सृष्टिकाले च अस्य जगतः ब्रह्माण्डस्य अखिलचराचर जगतः यदा लयः भवति तदानीम् अनन्ते ब्रह्मणि अनन्ते भगवति विष्णौ किं लयकाले सर्वं तत्रैव लयं याति। किं भवति? प्रविष्टेषु अपि बहुषु अपि लयकाले अनन्ते यदवत् अस्मिन् विकारः न भवति तथैव सृष्टिकाले अनन्ते अच्युते, सृष्टिकाले अनन्ते अच्युते बहुष्वपि निःसृतेषु अपि विकारः न भवति तथैव अस्य खहरस्य स्थितिः। आशयः कः? यथा अस्य जगतः सृष्टिकाले भगवतो विराट रूप पुरुषस्य शरीरात् उत्पन्नमिदं जगत् यथा निःसृतं भवति परन्तु भगवतः शरीरं निर्विकारं तथैव तिष्ठति। पुनश्च लयान्ते भगवतः विष्णोः शरीरे पुनः इदं जगत् प्रविशति परन्तु तस्मिन् शरीरे पुनरपि विकारः न दृश्यते। अतः सृष्टिकाले लयकाले च उभयत्र संपूर्ण जगतः निःसृतेषु अपि सृष्टिकाले च लयेष्वपि शरीरे यथा अनन्ते अच्युते यथा विकारः न भवति तथैव खहर राशौ किमपि वयं योजयामः किमपि वयं ततः नियोजयामः तत्र कश्चनपि विकारः अस्माभिः अवलोकयितुं न शक्यते इत्येव खहरस्य वैशिष्ट्यं। वैशिष्ट्यं किम्? आचार्येण खहरस्य तुलना भगवद् विष्णोः सकाशात् विहिता। यथा मंगलाचरणे आचार्येण उक्तमासीत् उत्पादकं यत् प्रवदन्ति बुद्धेः अधिष्ठितं सत्पुरुषेण सांख्याः व्यक्तस्य कृत्स्नस्य तदेक बीजम्। इदमेव बीजमस्ति सकल जगतः व्यक्तस्य सकल जगतः कृत्स्नस्य सकल जगतः अयं भगवान् विष्णुरेव आधारभूतः। यथा तस्मिन् शरीरे कश्चनपि विकारः न तु प्रलयकाले न वा लयकाले भवति सृष्टिकाले भवति तथैव तर्हि अन्वयः जायते यथा बहुषु अपि निःसृतेषु अथवा बहुषु अपि प्रविष्टेषु विकारः न भवति अनन्ते अच्युते तथैव अस्मिन् खहर राशौ अपि बहुषु अपि प्रविष्टेषु निःसृतेषु विकारः न भवति। भूतगणेषु यदवत् यथा भूतगणेषु प्रविष्टेषु अथवा भूतगणेषु निःसृतेषु विकारः न भवति तथैव खहर राशौ अपि बहवीषु संख्यासु यदि प्रवेशः क्रियते उत वा बहवीनां संख्यानां प्रयोगः क्रियते अथवा संख्यासां निस्सारणं क्रियते संख्यानां तदानीमपि तत्र विकारः नायाति। अतः यथा भगवतः विष्णोः स्वरूपादिकं गुणादिकं विद्यते तथैव अस्य खहर राशेः अपि स्वरूपं विद्यते इत्येव खहरस्य अनन्तस्य च पर्यायत्वं कथं संगच्छते इति आचार्याणां कश्चन अभिप्रायः अत्र वर्तते। पुनः इदमेव मानम् अस्माकं गणितशास्त्रे खहरपदेन उच्यते अनन्तपदेन उच्यते। इयं परिकल्पना गणितीयरीत्या शून्यस्य इयं विन्यासरीतिः
आचार्य भास्करम अंतरा केनापि आचार्येण न प्रतिपादिता। आचार्येण लीलावत्यामपि खहरस्य इयं परिपाटी अनुसृता। अव्यक्त गणिते अपि कथंचित् यदि कस्यचन अव्यक्तस्य मानं शून्यं भवति तदानीं तद् अव्यक्तं खहरं प्रति याति। अतः खहरस्य किमपि विशिष्टं वैशिष्ट्यम् आचार्येण अत्र प्रतिपादितम्। अतः खहर षड्विधे यावन्ति सूत्राणि लीलावत्यां प्रतिपादितानि तानि एव अनुसृत्य किमपि वर्णव्यत्यासेन धनवर्णव्यत्यासेन उतवा खहर कल्पनाया किं वैशिष्ट्यम् अत्र इति आचार्य भास्करेण अस्मिन् सूत्रे निरूपितम् इत्येव विनिवेद्य अद्यतनीयम् इदं व्याख्यानम् अत्रैव उपसंहरामः। अग्रिमे चर्चाक्रमे वयम् अनेकवर्णसमीकरणे अव्यक्तगणिते च कानि सूत्राणि आचार्य भास्करस्य का रीतिः का च विशिष्टा पद्धतिः इति वयम् अग्रे नेष्यामः। इदानीं तावत् खहर परिकल्पनायाम् अत्रैव विरम्यते वाग्व्यापारात्। धन्यवादाः, सर्वेभ्यो प्रणामाः।